संवर्णः सन्नो भवद्वर्यमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि श्रुतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्भक्तारमवतु अवतु माम् अवतु भक्तारः। ॐ शान्ति शान्ति शान्तिः। श्रीक्षाम्याख्यास्यामः वर्णस्वरः मात्राबलं सामसन्धानः इत्युक्तशिक्षाध्यायः सहनौ यशः सहनौ ब्रह्मवक्षसं अदादस्सहुञ्जिताय उपनिषदु व्याख्यास्यामः पञ्चस्वधिकरणेषु अधिरोगमधिज्योतिषमधिविद्यमधिप्रजमध्यात्मम् आहासहुञ्जिता इत्यादश्यते अदादिलोकम् पृथिवीपूर्वरूपम् योरुत्तररूपम् आकाशस्सन्धिः वायुः सन्तानम् इत्यधियोगम् अदादिज्योतिषम् अग्निपूर्वरूपम् आदित्य उत्तररूपम् आपस्सन्धिः वयुर्सन्तानम् इत्यधिज्योतिषम् अदादिविद्यम् आचार्यपूर्वरूपम् अन्देवाद्युत्तररूपम् विद्यासन्धिः नवजनगुं सन्तानम् इत्यधिविद्यम् अथादिप्रजम् मातापूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रजननगुं सन्तानम् इत्यधिप्रजम् अथाध्यात्मम् अतराहणपूर्वरूपम् उत्तराहणरुत्तररूपम् वाक्सन्धिः जिह्वासन्तानम् इत्यध्यात्मम् इति मामहासहुञ्जिताः य एव वेदामहासहुञ्जितां ज्ञाता वेद सन्दीयते प्रजया पशुभिः ब्रह्मवर्चसेन अन्नाद्येन सुवर्ग्येन लोकेन यच्छन्दतां वृषभो विश्वरूपः सन्दोभ्यो समुद्रः सम्बभूव समेन्द्रो मेधया प्रणोतु अमृतस्य देवधारणो भूयासं शरीरं मे विसर्जनं जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरि विश्रुवं ब्रह्मणः कोशोऽसि मेधया विहितः सुतं मे गोपाय आवहन्ति विदन्वाना कुर्वाणाधीरमात्मनः वासागुं सिममगावच्य अन्नपाने सर्वदा ततो मे श्रियमावः लोमसां पशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा यशोदनीसानि स्वाहा श्रेयान्वज्रदोषानि स्वाहा तन्मावः प्रविशानि स्वाहा समावः प्रविश स्वाहा तस्मिन् जगत्स्वसागे निवताकं द्वयमुजे स्वाहा यदा भद्रवतायन्ति यदा मासा अभज्जनम् एवं मां ब्रह्मचारिणः दातरायन्तु सर्वतः स्वाहा प्रमावद्यस्व भूर्भुवस्सु वरिदिवायेदास्त्रिशो व्याहृतयः तासामुखस्मैतां चतुर्थी
माहासमस्य प्रवेदयते महैः तद्ब्रह्म स आत्मा अन्धान्यन्या देवताः भूरिदिव अयं लोकः भुवैद्यन्तरिक्षं सुवरिद्यसौ लोकः महैत्यादित्यः आदित्ये नवाव सर्वे लोका महीयन्ते भूरिदिव अग्निः भुव इति वायुः सुवरिद्यादित्यः महैः चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतिगुंसि महीयन्ते भूरिदिव भुव इति वामानि सुवरिद्यजोगुंसि महैरि ब्रह्म ब्रह्मणा वाव सर्वे महीयन्ते भूरिदिवै प्राणः भुवैद्यपानः सुवरिदिव्यानः महैर्जन्नाम् अन्नेन वाव सर्वे प्राणा महीयन्ते आवायेनाशतस्रश्चतुर्था सदस्रश्चतस्रो व्याहृतयः आयो वेद सवेद ब्रह्म सर्वे स्मै देवा बलिमावहन्ति स एषोऽन्तर्हृदय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण दालुके य एषस्तन इवावलम्बते सेन्द्रयोनिः यत्रासौखे शान्तो विवर्तते नमोऽशीर्षभवानि भूरित्यग्नौ प्रतिष्ठति भुव इति वायौ सुवरित्यादित्ये महैः ब्रह्मणि आप्नोति स्वराज्यम् आप्नोति मनसस्पतिः वाक्पतिः चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्म सत्यात्मः प्राणारामं मन आनन्दं शान्तिसमृद्धममलम् इति प्राचीनयोग्योपास्व पृथिव्यन्तरिक्षं द्यौ दिशो वाङ्गरिषाः अग्निर्वायुरादित्यचन्द्रमा नक्षत्राणि आवोषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अदाध्यात्मम् प्राणो व्यानमुदानः समानः चक्षुश्रोत्रं मनोवाक्यग त्वत्सर्वमागुं सद्गुत्रावास्ति मज्जा एतदधि विजाय ऋषिरवोचते पाङ्गं वा इदगुं सर्वं पाङ्गेनैव पाङ्गर्गशृणोतीति ओमिति ब्रह्म ओमितीदगुं सर्वम् ओमित्येतदनुवृद्धिर्मवाप्यो श्रावयेत्याश्रावयन्ति ओमिति सामानि गायन्ति ओगुं सोमिति सप्राणि सपुंसन्ति ओमित्यद्वर्योर्प्रतिगृणं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मण प्रवक्षन्नाह ब्रह्मोपाप्नवानिति ब्रह्मैवोपाप्नोति कृतञ्च स्वाध्याय प्रवचने च सत्यञ्च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च तमश्च स्वाध्याय प्रवचने च समस्य स्वाध्याय प्रवचने च अग्नियस्य स्वाध्याय प्रवचने च अग्निहोत्रस्य स्वाध्याय प्रवचने च अधिकस्य स्वाध्याय प्रवचने च मानुषस्य स्वाध्याय प्रवचने च सुजातस्य स्वाध्याय प्रवचने च प्रजनस्य स्वाध्याय प्रवचने च प्रजास्य स्वाध्याय प्रवचने च सत्यमिति सत्यवचाराधीतनः अवैति नमो नित्यपौरुषिष्टिः स्वाध्याय प्रवचने वेदिनामोद्गल्यः तद्दिनः अहं वृक्षक्षरेरिव कीर्तिविष्टङ्गिरेरिव उत्तममित्रो वाजिनीव स्मृतमस्मि द्रविणवंशवत्ससां सुमेधामृतोक्षितः इति सर्वो वेद
वासिनमनुशास्ति सत्यं वद कर्मं जय स्वाध्यायाः प्रमदः आचार्याय प्रियं धर्माविरुद्ध्य प्रजाधन्तुं माव्यवसेत्सि सत्यान्न प्रवदितव्यं धर्मान्न प्रवदितव्यं कुशलान्न प्रवदितव्यं पूज्यैन प्रवदितव्यं स्वाध्याय प्रवचनाभ्यान्न प्रवदितव्यं देवपितृकार्याभ्यान्न प्रवदितव्यं मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवत्सानि कर्माणि तानि सेवितव्यानि नो इतराणि यान्यस्माकं सुचरितानि तानि तयोपास्यानि नो इतराणि एकेदात्मश्रेया पुंसो ब्राह्मणाः येषां प्रयासनेन प्रस्तुतितव्यं श्रद्धया देयम् अश्रद्धया देयं श्रिया देयं प्रिया देयं विया देयं संविदा देयं अरयविदे कर्मविधिता वृत्तविधिता स्यात् एतत्र ब्राह्मणाः सम्मर्शिनः युक्ताः अलुष्या धर्मकामाशु यदा ये प्रवर्तेरन् तदा तत्र वर्तेराः अदाख्याख्यादेषु एतत्र ब्राह्मणाः सम्मर्शिनः युक्ताः अलुष्या धर्मकामाशु यदा तेषु वर्तेरन् तदा तेषु वर्तेराः एषा वेदः एष उपदेशः एषा वेदोपनिषत् एषदं शासनम् एवमुपासितव्यम् एवं वेदुवाचम् तन्नो मित्रशम्बर्णः तन्नो भवत्पर्यमा तन्न इन्द्रो बृहस्पतिः तन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशं बुधवादिशं सत्यवादिशं तन्नामावीत् तत्पत्तानमावीत् आवीश्वर ओम शांति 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 सकलभवतु सकलो भुनक्तु सकवीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शांति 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 यज्ञसमाभोक्यादवो यज्ञक्रियादिशो न्यूनं सम्पूर्णदां सुरमात्राविहीनन्दिवदाक्षरविवर्जितं न्यूनादितं यद्विद्यरावेद्येते हृदये